शांतिपाठः मांडुक्य उपनिषदः ओम भद्रे कर्णे भी श्रृणुयाम देवः भद्रं पश्येमाक्षभिर्यजत्रः स्थिरै अंगे तुष्टवासः तनुभिर्व्यशेम देवहितं यदायुः स्वस्तीन इंद्रो वृद्धश्रवाः स्वस्तीन पूषा विश्वदेवः स्वस्तीन तार्क्षः अरिष्टनेमिः स्वस्तीन बृहस्पतिर्दधातुः ओम इति एतद् अक्षरम् इदं सर्वं तस्य उपव्याख्यानम् भूतं भवत् भविष्यत् इति सर्व ओंकार एवम् यच्च अन्यत्रिकालातीतं तदपि ओंकार एवम् ओम सर्वहि इति एतद् ब्रह्मम् अयमात्मा ब्रह्मा सह अयमात्मा चतुष्पादः जागरितोस्थानो बहिष्प्रज्ञः सप्तांग एकोन विशन्ति मुखः स्थूलभुक् वैश्वानरः प्रथमपादः स्वप्नस्थानो अन्तःप्रज्ञः सप्तांग एकोन विशन्ति मुखः प्रविविक्तभुक् तेजसौ द्वितीयः पादः यत्र सुप्तो न कांचन कामं कामयते न कांचन स्वप्नं पश्यति तत् सुषुप्तम् सुषुप्तस्थान एकीभूतः प्रज्ञानघन एव आनंदमयः या आनंदभुक् चेतो मुखः प्राज्ञः तृतीयपादः एषा सर्वेश्वरः एषा सर्वज्ञः एषः अन्तर्यामिः एषः योनिः सर्वस्य प्रभावः अपि अयौ हि भूतानां न अन्तःप्रज्ञं न बहिष्प्रज्ञं न उभयतःप्रज्ञं न प्रज्ञानघनं न प्रज्ञं न अप्रज्ञम् अदृष्टम् अव्यवहार्यम् अग्राह्यम् अलक्षणम् अचिन्त्यम् अव्यपदेशम् एकात्मप्रत्ययम् सारम् प्रपञ्चमुपशमम् शान्तम् शिवम् अद्वैतम् चतुर्थम् मन्यते सा आत्मा सा विज्ञेयः सः अयम् आत्मा अधि अक्षरम् ओङ्कारः अधिमात्रम् पादः मात्राश्च पादः अकारः उकारः मकारः इति जागरितोस्थानो वैश्वानरोकारः प्रथमा मात्रा आप्तेः आदिमत्वात् वा आप्नोति हवै सर्वकामान् आदिश्च भवति यः एवं वेदः स्वप्नस्थान तेजस उकारो द्वितीया मात्रा उत्कर्षात् उभयत्वात् वा उत्कर्षति हवै ज्ञानसन्ततिं समानाश्च भवति न अस्य ब्रह्मवित्कुले भवति यः एवं वेदः सुषुप्तस्थानः प्राज्ञो मकारः तृतीया मात्रा मितेः अपितेः वा मिनोति हवा ईदं सर्वं पितिश्च भवति यः एवं वेदः अमात्रः चतुर्थः अव्यवहार्यः प्रपञ्चोपशमः शिवः अद्वैतः एवं ओंकारः आत्मा एव संविशति आत्मना आत्मानं यः एवं वेदः इति मांडुक्योपनिषदस्समाप्तः ॐ शान्तिः शान्तिः शान्तिः